नमस्कार मित्रांनो श्री स्वामी समर्थ जय नवनाथ श्री गुरुदेव दत्त हा शाबरी मंत्र संपूर्ण कुटुंबाचे रक्षण करतो आणि येणारे संकट टळते व येणाऱ्या वाईट शक्तीपासून संरक्षण होते खूप शक्तिशाली मंत्र आहे रोज सकाळी किंवा संध्याकाळी धूप लावून देवासमोर हा मंत्र बोला किंवा ऐका खूप चांगले अनुभव येतात मंत्र असा आहे अथ शाबरी मंत्र या मंत्राचे पठण रोज एकशे आठ वेळा केल्यास खूप चांगले अनुभव येतात ओम नम शांते प्रशांते रिं र्री सर्व क्रोध प्रशमनी स्वाहा ओम नम शांते प्रशांते रिं रिं सर्व क्रोध प्रशमनी स्वाहा ॐ नमः शान्ते प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमनि स्वाहा ॐ नमः शान्ते प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमणि स्वाहा ॐ नमः शान्ते प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमनि स्वाहा ॐ नमः शान्ते प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमणि स्वाहा ॐ नमः शान्ति प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमणि स्वाहा ॐ नमः शान्ति प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमनी स्वाहा ॐ नमः शान्ते प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमणि स्वाहा ॐ नमः शान्ते प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमणी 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 स्वाहा ॐ नमः शान्ति प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमणि स्वाहा ॐ नमः शान्ति प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमणि स्वाहा ॐ नमः शान्ति प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमणि स्वाहा ॐ नमः शान्ति प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमनि स्वाहा ॐ नमः शान्ति प्रशान्ते ह्रीं ह्रीं सर्वक्रोधप्रशमनि स्वाहा ॐ नमः शान्ति प्रशान्ते ह्रीं ह्रीं सर्वक्रोध स्वाहा ॐ नमः शान्ति प्रशान्ते ह्रीं रीं सर्वक्रोध स्वाहा